सर्वं कुर्माहि कुन्तो पूर्णं जगत् अहिंस सर्वाज्यं भयं सर्वातदातु धान्यो धराते पारातु असौ दत्ताम्रो आयुन उत वपुः सुमङ्गलः जागमेद धीमहि उपा अदिसन्नुजाः सर्वधूवे असर्वाणो हन्तेभ्यो करं नमः क्रमं च धन्वन् शिवयोरास्यो जामा जास्यते हस्तैरवः पराता भगवो भव भुजन्धनुः कपदिनो विसर्वाण्यमायुक्तमहतो भगवते धनं तयास्मान् विश्वतत्त्वमस्मया परिभुजा परिते धन्वानो हेति अस्मान् जयतुतः अथो दायिपुस्तवारे अस्मान् निदेहितम् आवातव्याधनकगुं तात्राक्षसे गुरे निःशल्यानां मुखाशिवोनः शिवनामानुचितम् मानो वदेहे पितरं मोतमातरं मानः प्रियासवीरानुपराधिनो भगवन्तः कदन्त्वा हवामहे नमातं भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च ॐ सत्यो जातं प्रपद्यामि सत्यो जाताय नमो नमः ॐ सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो देवासारि तत्पूरिता नीतारासुर ॐ नमः पार्वतीपते हर हर महादेव शुद्धस्नानम् ॐ शुद्धवालः अच्छन्नमीमदन्तर्यप्रिया अबोधद असोदरक्तादियोगां विन्दते हरि ओषधिरोरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमाला कृतान्तकायि कपालमाता